प्रतिसिद्धकुञ्जिकास्तोत्रम् शिव उवाच शृणुदेपि प्रवक्षामि कुञ्जिकास्तोत्रमुत्तमम् एनमन्तः प्रभावेन चण्डीजापः शुभो भवे न कवचं कीलकं न रहस्यकम् न ना सूक्तं नापि नन्यासो न ना च वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभे अतिगुह्यतरं देवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन नीरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्येत्कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं चामुण्डायै विच्चै ॐ ग्लौं ॐ क्लीं जूं सः ज्वालय ज्वालय ज्वलजल प्रज्वल प्रज्वल ॐ ऐं ह्रीं क्लीं विच्चै ज्वल हं संं षं फट् स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्र्यै च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धिं कुरुष्व मे अङ्कारी सृष्टिरूपायै ईङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च चा, अङ्कारी वरदायिनी पिच्छैचाभयदा नित्यं नमस्ते मन्तरूपिणी धां धीं धुं धूर्जटे पत्नीं वां वीं हूं वागधीश्वरी क्रां क्रीं क्रूं कालिकादेवी शां श्रीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 वनादिनी भ्रां भ्रीं भ्रूं भद्रे भवान्यैते नमो नमः ॐ अं कं चं टं तं पं यं शं विं दुं ऐं विं हं षं जिज्जाग्रं धिज्जाग्रं त्रोटय त्रोटय दीप्तं गुरुगुरु गुरु स्वाहा पां पीं पुं पार्वतीपूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तशतीदेव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि रन्निरोदनं यथा इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वतीसंवादे कुण्युकोस्तोत्रं सम्पूर्णम्